नमो वः मम नाम दर्शनः अपरश्च संस्कृतानुरागी कोइराला संस्कृतप्रसारिण्यां भवतां सर्वेषां स्वागतमस्ति नवशृङ्खलेयं च वर्तते गणितविषयमधिकृत्य तावदद्यतनो विषयो वर्तते पाय् इति करणी संख्या कथं भवितुमर्हति ततश्च अपरिमेयसङ्ख्या यदा कदा कथ्यते कथं पाय् भवितुमर्हति इति चर्चते चर्च्यवद प्रथम तो वक्त यदर पाय परिभाषा का वर्त है पाय संख्या परिभाषा अतीव सरलपरीषा वर्त है पाय संख्या पाज्यते व्यास तर्हि पाय फलूपेण आया तदव पाय सरला परिभाषा वर्त है किंतु कथ संख्या कथम चपरीमेयस अपरीमेयकर्णी संख्या न भग्नांशरूपेण प्रदर्शयितुं शक्यते पायिसङ्ख्याम् इदानीं चर्च्यते तदपि तत्र तावत् तु वृत्तस्य परिभाषा अपि गृहीतव्या वर्तते कथं वृत्तं स्रष्टुं शक्यते तावदत्र एकं केन्द्रबिन्दुं चित्वा तस्य पार्श्वे एव ऋजुदूरत्वे अपरश्च केन्द्रबिन्दुश्चयनीयो वर्तते एवं क्रमेणैव यथाशक्यम् अनन्तबिन्दवः निर्मितव्यः तेनैव वृत्तस्य सृष्टिर्भवति किन्तु अस्मिन् विषये ध्येयविषयोऽयमस्ति यत् सर्वत्रैव समानमेव दूरत्वं भवेत् सह सर्वेषामपि बिन्दूनां तदेव ध्येयविषयोऽयं किन्तु यदि कश्चन तर्कयति य तत्र परिभाषया एव भग्नांशरूपेण दर्शयितुं शक्यते पाय् इति सङ्ख्यां तर्हि तस्य संशयनिवारणं भवेदिदानीमेव वस्तुतः परिधिं न सम्यक्तया मातुं शक्यते वृत्तकार्याकृते सत्यपि असमानता द्रष्टुं शक्यते तत्र तेन हि न पूर्णतया विशुद्धतया च परिधिं मातुं न शक्यते तेन हि अपरिमेयसङ्ख्या पाय् इति ज्ञायते ततश्च यदि सङ्गणकेनैव वृत्तनिर्माणं वयं कुर्मः तत्र दर्शिकायाः चित्रकणाः दृश्यन्ते तेनैव समानदूरत्वं लब्धुं न शक्यते एवे सिर्भवर्नशुद्धतया श्यवन लब्य है इति तो सप्तेन भक्ता द्वांशति कि संख्यपरा संख्या भगनाश्या पाय किंतु संख्या मानन तो निकटतरा वर्त है इं संख्या अभी किंतु न अत्र पश्य को भेद की अमूयो मनमतीवन निकटम वर्त वर्तते किंतु तथा सत्यपि पार्थक्यं तत्र एवं च आर्यभट्टस्य वर्तते अतीवश्लाघ्यं कार्यमेतस्मिन् विषये पाय् इति सङ्ख्यायाः मानं दातुम् अत्र तावत् अहं श्रावयामि श्लोकमेकं चतुरधिकं शतमष्टगुणं द्वाषष्टिस्तथा सहस्राणाम् अयुतद्वयस्य विष्कम्भस्यासन्नो वृत्तपरिणाहः अत्र तावत् चतुरधिकं शतं चतुरधिकं शतम् शतम। अष्टगुणं द्वाषष्टिस्तथा सहस्राणां ततच आयुत विष्ट अस्मा वृत्परिणा अत्रदाया अस्मक वृत्परिण क्रमेण आया पाये संख्या मान एक चुरी एक षड दशमलवोत्तर किंतु प्रश्नोये यद्र आवश्यकता वर्त है वायी संख्या विशुद्धतर मानं प्राप्त वा विशुद्धतमं मानं प्राप्तुम् अस्मिन् काले यतः साम्प्रतिके काले सङ्गणकैः सङ्गणकः क्रियते ततश्च तत्र विशुद्धतरं मानं प्राप्तुं स्पर्धा भवति एवञ्च अहं चिन्तयामि यदत्र एतस्य आवश्यकता नास्ति यादृशी वर्तते तावद् विशुद्धता अस्मिन् काले पर्याप्ता एव सा किन्तु तथापि तत्र विशुद्धगणितस्य कृते तु भवेदेव आत्मशुद्धये